दीपस्त्वमेव जगतां दयिता रुचिस्ते दीर्घं तमः प्रतिनिवर्त्यम् इदं युवाभ्याम् स्तव्यं स्तवः प्रियमतः शरणोऽपि वश्यम् स्तोतु भवन्तम् अभिलष्यति जन्तुरेषः दीपं पापहरो नृणां दीप आपन्निवारकः दीपो विदत्ते सुकृतम् दीपः सम्पत्प्रदायकः देवानां तुष्टिरो दीपः पितृणां प्रीतिदायकः दीपज्योतिर्परब्रह्म दीपज्योतिजनार्दनः दीपो हरतु मे पापम् सन्ध्यादीप नमोऽस्तु ते शुभम् कुरुष्व कल्याणम् आरोग्यम् सुखसम्पदम् मम बुद्धिप्रकाशम् च दीपज्योतिर्नमोऽस्तु ते यास्त्रिपतिव्रता लोके गृहम् दीपैस्तु पूरयेत् दीपप्रदक्षिणम् कुर्यात् सा भवेत् वै सुमङ्गला।